श्रीशिवमहिम्न स्तोत्रम् महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकसस्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदयरक्षा प्रलयकृत त्रयी वस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहेके जडधियः किमिह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यवनसरदुःस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीयत्तव वरदतन्त्रोपकरणम् सुरास्तां तां रिद्धिं दधति तु भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चिद्ब्रूते सकलमपरस्त्वं ध्रुवमिति परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्नेमि त्वां न खलु ननु दृष्टा मुखरता त्वात्मानं यत्नाद्यदुपरि विरिञ्चिर्हरिरधः परिच्छेत्तुं यातावनिलमनलस्कन्दवपुषः ततो भक्तिश्रद्धा भरगुरुगृणाभ्यां गिरिशयत स्वयं तस्थेताभ्यां त्वयि किमनुवर्तिर्न फलति अयतनादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् भृतरणकण्डूपरवशान् शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुवजनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रयमतः अलव्यापातालेऽप्यलचलति ताङ्गुष्ठिशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः
यदङ्घ्रिसूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तचित्रं तस्मिन् वरिवरिसति त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्डशयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयन विषं संहृततवः सकलमाशः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः स पश्यन्नीश त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशि सुपथ्यः परिभवः महीपादाघाता व्रजति सहसा संशयपदम् पदं विष्णोर्भ्याम्यद्भुजपरिघरुग्णग्रहगणम् मुहुर्दौर्ध्यस्थं यात्यनिभृतजटा ताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता वियद्व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलदुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिम दिव्यं तव वपुः रथः शोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयः क्रीडन्त्यो न खलु परतन्त्रः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां कृतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धां बद्धा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः कृतुपरितधीशस्तनुभृतां ऋषीणामार्वीज्यं शरणदशः सुरगणाः कृतोभ्येषस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हि मखा सतां वर्त्य त्यक्त्वा श्रुतिसमधिगम्यं सह भुवं कृणामप्युन्मूल्य स्वजनविषयस्नेहगुणितां द्विजः कृन्तन् पादे पितरमपराद्धं त्वयि विभो मनुष्यत्वं सद्यस्त्रिदश परिणामेन विजहौ प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूतामृरमयि सुमृष्यस्य वपुषा धनुषपाणेर्यातं दिवमपि सपत्राकृतममुं प्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसाधृतधनुषमह्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना अत्वेति त्वामद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचः सहचराः
चिताभस्मालेपः स्रगपिनककोटिपरिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलम् तथापि स्मृतॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्षिते सविधमविधायात्तमरुतः प्रहृष्य द्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः यदालोक्याह्लादं हृदय इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्त्वत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरं न विद्यस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं त्रिस्रो वृत्ति स्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्णविकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदं भवः शर्वो रुद्रः पशुपतिरथोग्रः स च महास् तथा भीमेशानाविति यदि भिधानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणिहितनमस्योऽस्मि भवते नमो नेदिष्टाय प्रियवरदविष्टाय च नमः नमः शोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वरसिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रबलतमसे सत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितमवन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् वपुः प्रादुर्भावादनुतमितदं जन्मनि पुरा पुरारेण क्वापि क्षणमपि भवन्तं प्रणतवान् नमनमुक्तः सम्प्रत्यहमलनुरग्रेप्यनति मां नितीशक्षन्तव्यं तदितमपराधद्वयमपि असितगिरिसमं स्यात् कञ्जलं सिन्धुपात्रे सुरतरुवर्षाखालेखनी पत्रमुरवी यदि लिखति गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेः ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तं स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरुः परम् महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन्
ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकसस्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वरवाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदयरक्षाप्रलयकृत् त्रयी वस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहेके जडधियः किमिह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यवनसरदुःस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीयत्तव वरदतन्त्रोपकरणं सुरास्तां तां रिद्धिं दधति तु भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चिद्ब्रूते सकलमपरस्त्वं ध्रुवमिति परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्नेमि त्वां न खलु ननु दृष्टा मुखरता त्वात्मानं यत्नाद्यदुपरि विरिञ्चिर्हरिरधः परिच्छेत्तुं यातावनिलमनलस्कन्दवपुषः ततो भक्तिश्रद्धा भरगुरुगृणाभ्यां गिरिशयत स्वयं तस्थेताभ्यां त्वयि किमनुवर्तिर्न फलति अयतनादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् भृतरणकण्डूपरवशान् शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुवजनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रयमतः अलव्यापातालेऽप्यलचलति ताङ्गुष्ठिशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः यदङ्घ्रिसूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तचित्रं तस्मिन् वरिवरिसति त्वच्चरणयोः न कस्याप्युन्नत्या
प्रत्यये भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड शयचकित देवासुर कृपा विधेयस्यासीद्य स्त्रिनयन विषं संहृत तवः सकलमाशः कंठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्नीश त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशि सुपथ्यः परिभवः महीपादाघाता व्रजति सहसा संशयपदम् पदं विष्णोर्भ्याम्यद्भुजपरिघरुग्णग्रहगणम् मुहुर्दौर्ध्यस्थं यात्यनिभृतजटा ताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता वियद्व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलदुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिम दिव्यं तव वपुः रथः शोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथांगे चन्द्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयः क्रीडन्त्यो न खलु परतन्त्रः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां कृतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धां बद्धा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः कृतुपरितधीशस्तनुभृतां ऋषीणामार्वीज्यं शरणदशः सुरगणाः कृतोभ्येषस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हि मखा सतां वर्त्य त्यक्त्वा श्रुतिसमधिगम्यं सह भुवं कृणामप्युन्मूल्य स्वजनविषयस्नेहगुणितां द्विजः कृन्तन् पादे पितरमपराद्धं त्वयि विभो मनुष्यत्वं सद्यस्त्रिदश परिणामेन विजहौ प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूतामृरमयि सुमृष्यस्य वपुषा धनुषपाणेर्यातं दिवमपि सपत्राकृतममुं प्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसाधृतधनुषमह्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्दघटनात् अत्वेति त्वामद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचः सहचराः चिताभस्मालेपः स्रगपिनकक्रोटीपरिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स्मृतॄणां वरद परमं मङ्गलमसि
मनः प्रत्यक्षिते सविधमविधायात्तमरुतः प्रहृष्य द्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः यदालोक्याह्लादं हृदय इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्त्वत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरं न विद्यस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं त्रिस्रो वृत्ति स्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्णविकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदं भवः शर्वो रुद्रः पशुपतिरथोग्रः स च महांस्तथा भीमेशानाविति यदि भिधानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणिहितनमस्योऽस्मि भवते नमो नेदिष्टाय प्रियवरदविष्टाय च नमः नमः शोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वरसिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रबलतमसे सत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितमवन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् वपुः प्रादुर्भावादनुतमितदं जन्मनि पुरा पुरारेण क्वापि क्षणमपि भवन्तं प्रणतवान् नमनमुक्तः सम्प्रत्यहमलनुरग्रेप्यनति मां नितीशक्षन्तव्यं तदितमपराधद्वयमपि असितगिरिसमं स्यात् कञ्जलं सिन्धुपात्रे सुरतरुवर्षाखालेखनी पत्रमुरवी यदि लिखति गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तं स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरुः परम् महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः
अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकसस्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वरवाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदय रक्षा प्रलयकृत त्रयी वस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहेके जडधियः किमिह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यवनसरदुःस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवन जनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीयत्तव वरदतन्त्रोपकरणं सुरास्तां तां रिद्धिं दधति तु भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चिद्ब्रूते सकलमपरस्त्वं ध्रुवमिति परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्नेमि त्वां न खलु ननु दृष्टा मुखरता त्वात्मानं यतनाद्यदुपरि विरिञ्चिर्हरिरधः परिच्छेत्तुं यातावनिलमनलस्कन्दवपुषः ततो भक्ति श्रद्धा भर गुरुगृणाभ्यां गिरिशयत स्वयं तस्थेताभ्यां त्वयि किमनुवर्तिर्न फलति अयतनादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् भृतरणकण्डूपरवशान् शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्तेस्त्रिपुरहर विस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुवजनम् बलात् कैलासेऽपि त्वदधिवसतौ विक्रयमतः अलभ्यापातालेऽप्यलचलति ताङ्गुष्ठिशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः यदङ्घ्रिसूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तचित्रं तस्मिन् वरिवरिसति त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्डशयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयन विषं संहृत तवः
सकलमाशः कंठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्नीश त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशि सुपथ्यः परिभवः महीपादाघाताद् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्याम्यद्भुजपरिघरुग्णग्रहगणम् मुहुर्दौर्ध्यस्थं यात्यनिभृतजटा ताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता वियद्व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलदुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः शोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथांगे चन्द्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयः क्रीडन्त्यो न खलु परतन्त्रः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां कृतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धां बद्धा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः कृतुपरितधीशस्तनुभृताम् ऋषीणामार्वीज्यं शरणदशः सुरगणाः कृतोभ्रेषस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हि मखा सतां वर्त्य त्यक्त्वा श्रुतिसमधिगम्यं सह भुवं घृणामप्युन्मूल्य स्वजनविषयस्नेहगुणितां द्विजः कृन्तन् पादे पितरमपराद्धं त्वयि विभो मनुष्यत्वं सद्यस्त्रिदश परिणामेन विजहौ प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूतामृरमयि सुमृष्यस्य वपुषा धनुषपाणेर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसाधृतधनुषमह्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना अत्वेति त्वामद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचः सहचराः चिताभस्मालेपः स्रगपिनकक्रोटीपरिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स्मृतॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्षिते सविधमविधायात्तमरुतः प्रहृष्य द्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः यदालोक्याह्लादं हृद इव निमज्जामृतमयी
दधत्यन्तस्तत्त्वं किमपि यमिनस्त्वत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरं न विद्यस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं त्रिस्रो वृत्ति स्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्ण विकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणद गृणात्योमिति पदं भवः शर्वो रुद्रः पशुपतिरथोग्रः स च महांस् तथा भीमेशानाविति यदिभिधानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देव श्रुतिरपि प्रियायास्मै धाम्ने प्रणिहित नमस्योऽस्मि भवते नमो नेदिष्टाय प्रियवरदविष्टाय च नमः नमः शोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वरसिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रबलतमसे सत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितमवन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् वपुः प्रादुर्भावादनुतमितदं जन्मनि पुरारेण क्वापि क्षणमपि भवन्तं प्रणतवान् नमनमुक्तः सम्प्रत्यहमलनुरग्रेप्यनति मां नितीशक्षन्तव्यं तदितमपराधद्वयमपि असितगिरिसमं स्यात् कञ्जलं सिन्धुपात्रे सुरतरुवर्षाखालेखनी पत्रमुरवी यदि लिखति गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तं स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरुः परम् महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकसस्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः
मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदय रक्षा प्रलयकृत त्रयी वस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहेके जडधियः किमिह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यवनसरदुःस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद् भुवन जनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवर संशेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषाम् नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीयत्तव वरदतन्त्रोपकरणम् सुरास्तां तां रिद्धिं दधति तु भवद्भूप्रणिहिताम् न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चिद्ब्रूते सकलमपरस्त्वं ध्रुवमिति परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्नेमि त्वां न खलु ननु दृष्टा मुखरता त्वात्मानं यत्नाद्यदुपरि विरिञ्चिर्हरिरधः परिच्छेत्तुं यातावनिलमनलस्कन्दवपुषः ततो भक्ति श्रद्धा भर गुरुगृणाभ्यां गिरिशयत स्वयं तस्थेताभ्यां त्वयि किमनुवर्तिर्न फलति अयतनादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् भृतरणकण्डूपरवशान् शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्तेस्त्रिपुरहर विस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुवजनम् बलात् कैलासेऽपि त्वदधिवसतौ विक्रयमतः अलभ्या पातालेऽप्यलचलति ताङ्गुष्ठिशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदङ्घ्रिसूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तचित्रं तस्मिन् वरिवरिसति त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्डशयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयन विषं संहृततवः सकलमाशः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे
निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः स पश्यन्नीश त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशि सुपथ्यः परिभवः महीपादाघाताद् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्याम्यद्भुजपरिघरुग्णग्रहगणम् मुहुर्दौर्ध्यस्थं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता वियद्व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलदुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः शोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथांगे चन्द्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयः क्रीडन्त्यो न खलु परतन्त्रः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां कृतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धां बद्धा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः कृतुपरितधीशस्तनुभृताम् ऋषीणामार्वीज्यं शरणदशः सुरगणाः कृतोभ्रेशस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हि मखा सतां वर्त्य त्यक्त्वा श्रुतिसमधिगम्यं सह भुवं तृणामप्युन्मूल्य स्वजनविषयस्नेहगुणितां द्विजः कृन्तन् पादे पितरमपराद्धं त्वयि विभो मनुष्यत्वं सद्यस्त्रिदश परिणामेन विजहौ प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूताम्रिरमयि सुमृष्यस्य वपुषा धनुषपाणेर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसाधृतधनुषमह्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना अत्वेति त्वामद्दा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचः सहचराः चिताभस्मालेपः स्रगपिनकक्रोटीपरिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स्मृतॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्षिते सविधमविधायात्तमरुतः प्रहृष्य द्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः यदालोक्याह्लादं हृदय इव निमज्जामृतमयी दधत्यन्तस्तत्त्वं किमपि यमिनस्त्वत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च
परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरं न विद्यस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं त्रिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्णविकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदं भवः शर्वो रुद्रः पशुपतिरथोग्रः स च महांस् तथा भीमेशानाविति यदिभिधानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणिहितनमस्योऽस्मि भवते नमो नेदिष्टाय प्रियवरदविष्टाय च नमः नमः शोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वरसिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमतिसर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रबलतमसे सत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रे गुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशमश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितमवन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् वपुः प्रादुर्भावादनुतमितदं जन्मनि पुरारेण क्वापि क्षणमपि भवन्तं प्रणतवान् न मनमुक्तः सम्प्रत्यहमलनुरग्रेप्यनति मां नितीशक्षन्तव्यं तदितमपराधद्वयमपि असितगिरिसमं स्यात् कञ्जलं सिन्धुपात्रे सुरतरुवर्षाखालेखनी पत्रमुरवी यदि लिखति गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तं स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरुः परम्।